संवादे अहमस्मि अंकिता अत्र भवतां भवतीनां च स्वागतम् डीडी न्यूज वार्ता प्रसारणे अस्मिन् अद्य वार्ता प्रधानमंत्री नरेंद्र मोदी गतदिवसे गोवाराज्ये मुखद्वयपत्रस्य क्वीन इलेक्ट्रॉनिक क्वीन तस्य च आधारशिलां स्थापितवान् श्री नरेंद्र मोदिना अध्यक्ष ब्रिक्स सम्मेलनं समाप्तम् श्रीलंका विदानाभ्याम द्विपक्षीय वार्तावश्ये आतंकवाद प्रकरणेन भारतेन सह एकदम प्रकटितम् पञ्चदशे एकसहस्रस्य च मुद्रापत्राणां निरस्तरस्य अनन्तरम् अखिलेऽपि देशे पृथक् पृथक् बैङ्केभ्यो बहिः एकपुटश्च जनसमर्थाः दृश्यन्ते जनाः प्रशासनस्य निर्णयं च समर्थयन्ति केन्द्रीय गृहराज्यमन्त्री किरण रिजिजु प्रतिपादयत् यत् प्रशासनेन देशहिताय कठोरनिर्णयः विधीयते तेनोदीरितं यत् आतङ्कवादानि कपटमुद्राभिश्च उन्मूलनाय निर्णयम् अतिमहत्त्वपूर्णम् अस्ति वार्ता संस्कृत सम्पद्यते अधुना अभिनव वार्ताभिश्च श्वः पुनरागमिष्यामः भूयात् तावत् शुभमङ्गलं च धन्यवादः।